ओम श्री गणेशाय नमः। श्री दामोदर स्तोत्र। सिंधुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इंद्रियार्थेभ्यः त्यक्त्वा पुत्रगृहादिकं वृंदावने स्थितः कृष्ण मारिराधः दिवानिशम् निःश्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीये सकृद् मुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधम् सत्यव्रत उवाच नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियोलुखले धावमानं परामृष्टमत्यं ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुगमं मृजन्तं कराम्भोजयुगमेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहेश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुरनाथ गोपाल बालं सदा मे मनस्या विशास्तां किमन्यः इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धवक्त्रैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्या विरास्ता मलं लक्ष्यलाभे नमो देवदामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रं कृपादृष्टिवृष्ट्या तिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यं कुबेरात्मजौ वृक्षमूर्ते च यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकाम्ये प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्ते सुदाम्ने स्फुरद्दीप्तधाम्ने तथोरस्थविश्वस्य धाम्ने नमस्ते नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यं नारद उवाच सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये शनकैरभू श्रीनारायणस्तोत्रम् नारायणो यो नरभूजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायण देवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधार योऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे
मंत्रात्मको मंत्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मंत्राधिदेवो खिलमन्त्रगम्य तस्मादिनारायणदेवमीडे निश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितं संसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां ऋषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं पठितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीविष्णुस्तोत्र। नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पंकजनेत्राय नमः पंकजनाभये नमः पंकजसम्भूते संभवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासितास्ताय नमः कनकरेतसे तथात्मज्ञानयज्ञाय योगचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय शार्ङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नराः अपश्यद्भिर्जगदश्च दृश्यते हृदि संस्थितः बहिर्ज्योतिरलक्ष्यो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्येतदखिलं जगत् तस्मै समस्तजगतमामराय नमो नमः आद्यः प्रजापतिः सोऽपि पितॄणां परमः पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे यः प्रवृत्तिर्निवृत्तैश्च कर्मभिस्तु विरज्यते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते यस्तु सच्चिन्त्यमानोऽपि सर्वं पापं व्यपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे ये पश्यन्तखिलाधारमीशानमजव्ययं न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तम् यो यज्ञोऽप्यज्ञपरमैर्युज्यते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरं गीयते सर्ववेदेषु वेदविद्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भव प्रतिष्ठाय नमस्तस्मै महात्मने आब्रह्मस्तम्भ पर्यन्तं व्याप्तं येन चराचरं
मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहम् योऽत्र तोयस्वरूपस्थो बिभर्त्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं मूर्तं तमोऽसुरमयं तद्विधो विनिहन्ति यः रात्रिजं सूर्यरूपे च तमुपेन्द्रं नमाम्यहम् यस्याक्षिणे चन्द्रसूर्यौ सर्वलोकशुभाशुभम् पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहम् यस्मिन् सर्वेश्वरे सर्वं सत्यमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम् यद्येतत् सत्ययुक्तं मे भूयश्चातो जनार्दन सत्येन तेन सकलाः पूर्वन्तां मे मनोरथाः सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकम् वृन्दावने स्थितः कृष्ण मारिराधः दिवानिशम् निःश्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीये सकृद्मुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधम् सत्यव्रत उवाच नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियोलुखले धावमानं परामृष्टमत्यं ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुगमं मृजन्तं कराम्भोजयुगमेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहेश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुरनाथ गोपाल बालं सदा मे मनस्या विजास्तां किमन्यः इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धवक्त्रैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्या विरास्ता मलं लक्ष्यलाभे नमो देवदामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रं कृपादृष्टिवृष्ट्या तिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यम् कुबेरात्मजौ वृक्षमूर्ते च यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकाम्ये प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्ते सुदाम्ने स्फुरद्दीप्तधाम्ने तथोरस्थविश्वस्य धाम्ने नमस्ते नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यं नारद उवाच सत्यव्रतद्विजस्तोत्रम् श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये शनकैरभू श्रीनारायणस्तोत्रम्
नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायण देवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवो खिलमन्त्रगम्य तस्मादिनारायण देवमीडे निश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितं संसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायण देवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायण देवमीडे गुरुर्गुरूणां ऋषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायण देवमीडे इति नारायणस्तोत्रं फणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीविष्णुस्तोत्र नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पंकजनेत्राय नमः पंकजनाभये नमः पंकजसम्भूते संभवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासितास्ताय नमः कनकरेतसे तथात्मज्ञानयज्ञाय योगचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय शार्ङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नराः अपश्यद्भिर्जगदश्च दृश्यते हृदि संस्थितः बहिर्ज्योतिरलक्ष्यो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्येतदखिलं जगत् तस्मै समस्तजगतमामराय नमो नमः आद्यः प्रजापतिः सोऽपि पितॄणां परमः पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे यः प्रवृत्तिर्निवृत्तैश्च कर्मभिस्तु विरज्यते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते यस्तु सच्चिन्त्यमानोऽपि सर्वं पापं व्यपोहति
नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे ये पश्यन्तखिलाधारमीशानमजव्ययम् न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तम् यो यज्ञोऽप्यज्ञपरमैर्युज्यते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरम् गीयते सर्ववेदेषु वेदविद्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भव प्रतिष्ठाय नमस्तस्मै महात्मने आब्रह्मस्तंभ पर्यन्तं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहम् योऽत्र तोयस्वरूपस्थो बिभर्त्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं मूर्तं तमोऽसुरमयं तद्विधो विनिहन्ति यः रात्रिजं सूर्यरूपे च तमुपेन्द्रं नमाम्यहम् यस्याक्षिणे चन्द्रसूर्यौ सर्वलोकशुभाशुभम् पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहम् यस्मिन् सर्वेश्वरे सर्वं सत्यमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम् यद्येतत् सत्ययुक्तं मे भूयश्चातो जनार्दन सत्येन तेन सकलाः पूर्वन्तां मे मनोरथाः सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रगृहादिकम् वृन्दावने स्थितः कृष्ण मारिराधः दिवानिशम् निःश्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीये सकृद्मुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधम् सत्यव्रत उवाच नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियोलुखले धावमानं परामृष्टमत्यं ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुगमं मृजन्तं कराम्भोजयुगमेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहेश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुरनाथ गोपाल बालं सदा मे मनस्या विशास्तां किमन्यः इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धवक्त्रैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्या विरास्ता मलं लक्ष्यलाभे नमो देवदामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्रं कृपादृष्टिवृष्ट्या तिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यम् कुबेरात्मजौ वृक्षमूर्ते च यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकाम्ये प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह
नमस्ते सुदाम्ने स्फुरद्दीप्तधाम्ने तथोरस्थविश्वस्य धाम्ने नमस्ते नमो राधिकायै त्वदीयप्रियायै नमो नन्तलीलाय देवाय तुभ्यं। नारद उवाच सत्यव्रतद्विजस्तोत्रम् श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये शनकैरभू। श्रीनारायणस्तोत्रम् नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायण देवमीडे। पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे। मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवो खिलमन्त्रगम्य तस्मादिनारायण देवमीडे। निश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे। यस्याष्टवर्णं मनुराजमेकं समाश्रितं संसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायण देवमीडे। यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे। शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायण देवमीडे। गुरुर्गुरूणां ऋषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायण देवमीडे। इति नारायणस्तोत्रं फणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीविष्णुस्तोत्र। नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पंकजनेत्राय नमः पंकजनाभये नमः पंकजसम्भूते संभवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासितास्ताय नमः कनकरेतसे तथात्मज्ञानयज्ञाय योगचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय शार्ङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नराः अपश्यद्भिर्जगदश्च
दृश्यते हृदि संस्थितः बहिर्ज्योतिरलक्ष्यो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्येतदखिलं जगत् तस्मै समस्तजगतमामराय नमो नमः आद्यः प्रजापतिः सोऽपि पितॄणां परमः पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे यः प्रवृत्तिर्निवृत्तैश्च कर्मभिस्तु विरज्यते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते यस्तु सच्चिन्त्यमानोऽपि सर्वं पापं व्यपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे ये पश्यन्तखिलाधारमीशानमजव्ययम् न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तम् यो यज्ञोऽप्यज्ञपरमैर्युज्यते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरम् गीयते सर्ववेदेषु वेदविद्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भव प्रतिष्ठाय नमस्तस्मै महात्मने आब्रह्मस्तंभ पर्यन्तं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहम् योऽत्र तोयस्वरूपस्थो बिभर्त्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं मूर्तं तमोऽसुरमयं तद्विधो विनिहन्ति यः रात्रिजं सूर्यरूपे च तमुपेन्द्रं नमाम्यहम् यस्याक्षिणे चन्द्रसूर्यौ सर्वलोकशुभाशुभम् पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहम् यस्मिन् सर्वेश्वरे सर्वं सत्यमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम् यद्येतत् सत्ययुक्तं मे भूयश्चातो जनार्दन सत्येन तेन सकलाः पूर्वन्तां मे मनोरथाः सिन्धुदेशोद्भवो विप्रो नाम्ना सत्यव्रतः सुधीः विरक्त इन्द्रियार्थेभ्यस्त्यक्त्वा पुत्रिगृहादिकम् वृन्दावने स्थितः कृष्ण मारिराधः दिवानिशम् निःश्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तिके पूजयामास प्रीत्या दामोदरं नृप तृतीये सकृद्मुङ्क्ते पत्रं मूलं फलं तथा पूजयित्वा हरिं स्तौति प्रीत्या दामोदराभिधम् सत्यव्रत उवाच नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले भ्राजमानं यशोदाभियोलुखले धावमानं परामृष्टमत्यं ततो दूतगोप्या रुदन्तं मुहुर्नेत्रयुगमं मृजन्तं कराम्भोजयुगमेन सातङ्कनेत्रं मुहुश्वासकं पत्रिरेखाङ्ककण्ठं स्थितं नौमि दामोदरं भक्तवन्द्यं वरं देवदेहेश मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदं ते वपुरनाथ गोपाल बालं सदा मे मनस्या विजास्तां किमन्यः इदं ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धवक्त्रैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरं मे मनस्या विरास्ता मलं लक्ष्यलाभे नमो देव दामोदरानन्त विष्णो
प्रसीद प्रभो दुःखजालाब्धिमग्रं कृपादृष्टिवृष्ट्यातिदीनं च रक्ष गृहाणेश मामज्ञमेवाक्षिदृश्यम् कुबेरात्मजौ वृक्षमूर्ते च यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकाम्ये प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्ते सुदाम्ने स्फुरद्दीप्तधाम्ने तथोरस्थविश्वस्य धाम्ने नमस्ते नमो राधिकायै त्वदीयप्रियायै नमो नन्तलीलाय देवाय तुभ्यं नारद उवाच सत्यव्रतद्विजस्तोत्रम् श्रुत्वा दामोदरो हरिः विद्युल्लीला चमत्कारो हृदये शनकैरभू श्रीनारायणस्तोत्रम् नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायण देवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवो खिलमन्त्रगम्य तस्मादिनारायण देवमीडे निश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितं संसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायण देवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायण देवमीडे गुरुर्गुरूणां ऋषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायण देवमीडे इति नारायणस्तोत्रं फणितं त्रिपुरारिणा पठनात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीविष्णुस्तोत्र नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पङ्कजनेत्राय नमः पङ्कजनाभये
नमः पङ्कजसम्भूते सम्भवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासितास्ताय नमः कनकरेतसे तथात्मज्ञानयज्ञाय योगचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय शार्ङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नराः अपश्यद्भिर्जगदश्च दृश्यते हृदि संस्थितः बहिर्ज्योतिरलक्ष्यो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्येतदखिलं जगत् तस्मै समस्तजगतमामराय नमो नमः आद्यः प्रजापतिः सोऽपि पितॄणां परमः पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे यः प्रवृत्तिर्निवृत्तैश्च कर्मभिस्तु विरज्यते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते यस्तु सच्चिन्त्यमानोऽपि सर्वं पापं व्यपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे ये पश्यन्तखिलाधारमीशानमजव्ययम् न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तम् यो यज्ञोऽप्यज्ञपरमैर्युज्यते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरम् गीयते सर्ववेदेषु वेदविद्भिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भव प्रतिष्ठाय नमस्तस्मै महात्मने आब्रह्मस्तंभ पर्यन्तं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहम् योऽत्र तोयस्वरूपस्थो बिभर्त्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं मूर्तं तमोऽसुरमयं तद्विधो विनिहन्ति यः रात्रिजं सूर्यरूपे च तमुपेन्द्रं नमाम्यहम् यस्याक्षिणे चन्द्रसूर्यौ सर्वलोकशुभाशुभम् पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहम् यस्मिन् सर्वेश्वरे सर्वं सत्यमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम् यद्येतत् सत्ययुक्तं मे भूयश्चातो जनार्दन सत्येन तेन सकलाः पूर्वन्तां मे मनोरथाः।